स्फुरति इत्येवस्य फलं प्रोक्तम् आगमशास्त्रे। मुनिभ्रातावीतं कमलधियमम्बोधरुचिरद्युतिं व्याख्यामुत्रा कलनविलसद्दक्षिणकरं परं जानौ कृत्वा दृढकलित कक्षैकविवरं समासीनं व्यासं स्मरत निरतं पुण्यचरितम्। मुनिभ्रातेभ्यः मुनिः अत्र मुनीति पदेन सनग सनंदन सनत कुमार इत्यादिभ्यः परिवृतं शुकसौनकादिभ्यः यद्वा तत्र ये मरीचि पुलह भृगु अंगिरा इत्यादिभिः यद्वा मुनिभ्रातः मुनयः व्यासस्य स्वकीया शिष्याः पैल सुमन्तुः जैमिनिः और अन्यः जैमिनी पैलः सुमन्तुः जैमिनी एकापरः वर्तते शुकः वा शुकः अपि व्यासस्य शिष्य एव। तो एभ्यः परिवीतं विमलधियम् अम्भोदरुजति विशालबुद्धिः और अकर्किंचित् विमल अतीव निर्मल स्वच्छ बुद्धि बुद्धिमान भगवान व्यास अम्बोध रुचिरद्युतिम् अम्बोधः तर्हि अस्य कृष्णद्वैपायन इति नामः भवति भगवता व्यासस्य। द्वापरे देवी भागवती व्यासाः प्रतिकल्पे प्रतिचतुर्युग्यां पृथक् भिन्नं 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 येषां नाम भवति व्यासानाम्। एवं देवी भागवतरीत्या प्रतिकल्पे यद्वा प्रतिचतुर्युग्यां व्यासः भिन्नं भवति। अस्मिन् युगे अष्टाविंशतितमे कलियुगे व्यासः भवति कृष्णद्वैपायनः। द्वैपायनः द्वीपे गंगा यमुनयोर अंतर्वर्ती वेद्यां जातः अतएव द्वैपायनः। आयनः वा तत्र निकेतः स्थानं निवासः यस्य इति द्वैपायनः। कृष्णद्वैपायनः कृष्णवर्णात् कृष्णद्वैपायन इति व्यासः। तो यहापि करचरण अम्भोदवर्णः अम्भोद रुचिर द्युतिम अम्भोद कृष्ण मेघ सदृशी कांति यस्य तादृशः व्याख्या मुद्रा कलन विलसत् दक्षिणकरम। व्याख्या मुद्रा भवति हेतु मुद्रा तर्क मुद्रा ज्ञान मुद्रा अस्यैव चिन् मुद्रा इत्येव व्याख्या मुद्रायाः पर्यायाः सन्ति। तो कलन विलसत् दक्षिणकरम परम जानौ कृत्वा परम जानौ व्याख्या एवं दक्षिणकरम व्याख्या मुद्रां दक्ष जानौ इत्यत्र संस्थाप्य भवति ज्ञान मुद्रा व्याख्या मुद्रा। दृढ़कलित कक्षैक विवरम दृढ़कलित कक्षैक विवरम तत्र कक्के दृढ़कलित कक्षा कक्षैक विवरम समासीनम कक्षैक विवरम समासीनं व्यासं स्मरत। कक्षैक विवरम तत्र वृक्षमूले वा वृक्षैक विवरम कक्षैक विवरम इति यहापि स्पष्टं नास्ति। एकः पटलः वर्तते भविवत्रे पटलः वर्तते 34 पटलस्य श्लोकसङ्ख्या किम्? 68तमः श्लोकः। तत्र कक्षैकविवरः विवरम् इति तो अस्मिन् पदयोजनाकारेण और अस्य उपरि मन्ये विवरणम् एव नास्ति। विवरणटीका अत्र नास्ति। मुनिभ्रातावीतं विमलधयं कवित्वशक्ति प्रज्ञा ऐश्वर्यादि प्राप्त्यर्थं भगवतः व्यासस्य एवं विधं ध्यानं कुर्यात्। परम जानौ कृत्वा दृढ़कलित कक्षैक विवरम ये कक्ष विवरम दृढ़ कृत्वा अर्थात
वामहस्तं जानौ संस्थाप्य दक्षहस्तेन व्याख्यामुद्रां प्रदर्शयन्तं भगवन्तं व्यासम् अनेन व्यं व्यासाय नमः एनं मन्त्रं जपन् ध्यानं कुर्यात्। अस्य 8 सहस्र जपः भवति। तदनन्तरम् 8 शतवारम् अस्य होमः भवति। तेन अनुपमकवित्वं प्राप्यते। एको भगवता व्यासेन ये केनचित् ज्ञायते श्लोकसङ्ख्या सर्वेषु 18 पुराणेषु आहत्य कति श्लोकाः सन्ति शिवं मणिजी? जी स्वामी शरणाः। भगवतः वेदव्यासेन आहत्य जी कति श्लोकाः प्रणीताः? चतुर्लक्ष। लक्षचतुष्टयं या चतुर्लक्षपरिमितं श्लोकाः सन्ति और लक्षाधिकं सपादलक्षपर्यन्तं तु ये अष्टादशपुराणेषु आहत्य चतुर्लक्षपरिमिताः श्लोकाः सन्ति जी स्वामी शरण। और महाभारते सपादलक्षपरिमितं। जी तो एवं आहत्य सपाद 5 लक्षाधिकान् श्लोकान् निर्माय यः अस्य भगवता भाष्यकारेण ज्ञानावतारः इति लिखितं। भगवतः ज्ञानावतारेण भगवान् ज्ञानावतारः भगवान् वेदव्यासः श्लोकशतैरुपनिबबन्धः एवं लिखितम्। श्लोकशतैरुपनिबबन्धः नाम अनेन एवं सूच्यते यद् गीतायाः अपि भगवतः श्रीकृष्णेन अर्जुनाय या गीता उपदिष्टा सा गद्यात्मिका आसीत्। तस्य पद्यानुवादः पद्यरूपेण उपनिबद्धनम् अपि भगवतः व्यासेनैव कृतम्। अत एव भगवान् व्यासः विशालबुद्धिः और किं भवति अत्र ज्ञानावतारः भगवतः ज्ञानावतारः मन्यते वेदव्यासः। जी व्यासं शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। यतिभ्यः यतो अस्माकं गुरुपरम्परायां व्यासः भवति तो व्यासः जैमिनी सुमन्तु पैल और सुमन्तु पैल जैमिनी और अन्यः चतुर्थः कः आसीत् व्यासशिष्यः याज्ञवल्क्यः। याज्ञवल्क्यः सुमन्तु पैलः जैमिनी एभ्यः परिवीतः व्यासः समर्च्यते ध्यायते हूयते वा। निरुपम कविता प्रज्ञा व्याख्या श्री संपदा बहो मंत्र अनेन मंत्रेण साधितेन कविता कवित्र शक्ति स्फुरति कविता तत्र कवयिता कवित्रित्वं स्फुरति प्रज्ञा वर्धते व्याख्यानं भवति श्री और संपदा अपि प्राप्यते चतुर्विधं पाण्डित्यम् और धनादि वृद्धिरपि भवति। तो एवं करचरण पार्श्वमूलद्युलों हरे बिन्दुम् अग्रे पठ्यताम् 68तमः श्लोकः। इति संज्ञा करगण पार्श्वमूलद्युलो हरे बिंदु दुस्तरन्दुन् सरफरानालिकाद्यौ वर्त वर्मात्रिदुधान्तिको मुनयं ध्रुवादित्यात् अयुतं प्रजपे तत्शास्त्रादिकमन्ते जुहुयाद्दशाङ्कमाने तिल सर्पत पंडुलै ससाली हविराज्यै सुसमेधिते कृशानो उत्तुङ्गाद्रि प्रचेता अपि जन समीरौ धराभ्योमसंज्ञे प्राक्प्रत्यदक्ष सौम्या तदौपरि च दिक्षु प्रबद्धा प्रभास्यु तन्मध्यस्थान् विपक्षादिकहरिरुरुरन्तीन्द्रनागान् सचोरान् हन्ते हन्त्येतैर्मन्त्रिमुख्यौ मनुविहितबला व्याकुलानां सद्य एव निजरिपुमचलाद्यस्तैः संबाधवीतं मनुविरसालोभ्यां रुद्धनिवा क्लिश्वासवेगं तदुपरि गतबीजैः साधु संयत्त वक्त्रं दहतु ककवचास्त्रैर्द्विन्दुविप्रेत्यैव। शत्रुनिग्रहार्थम् अस्य मन्त्रस्य प्रयोगः भवति। अस्य नाम महासङ्कोचमन्त्रः यद्वा सङ्कोचकमन्त्रः। अत्र शत्रुमारणाय चौराणां वैफल्याय और निग्रहाय अस्य जपः क्रियते। करचरणार्थ अस्य प्रकृति सहस्र जप यदु जातं करचरण पार्श्व मूलद्युलोम अर्थात अस्य खट्त्रिंशत्तमे पटले 1विंशतितमे श्लोके अत्र शत्रुजयोपाये महासंकोचक मंत्रस्य धूम बीजम ह्रीं शक्तिः
ब्रह्मानुष्टुप् पर्वतादयः ऋष्यादयः अक चट तप हल ओम ह्राम इत्यादि युक्तैर अंगानि। वर्गादिको हलो मंदः संकोचाख्यो ध्रुवादिकः। वर्गाणाम् आदिः अकारः भवति, अकारे सानुस्वारः अकारः अम् भवति, तदनन्तरं कचट तप य इति पर्यन्तम् अर्धहकारः लकारः ओम और हृल्लेखः दुंसः हुं फट् इत्यनेन मन्त्रे अस्य नाम भवति संकोच मन्त्रः। तद्वद् ह्रां ह्रीं रूं ह्रैं ह्रूं ह्रः सर्वादौ अं कं चं टं तं पम् इति प्रणवः ओंकारः अं ओम राम और ओम कम ओम ह्रीम और चम ओम ह्रूम एवं योजनां कृत्वा करांगन्यासः हृदयादिन्यासं विधाय अस्य जपं कुर्यात्। अस्य षट्सहस्राधिकम् अयुतम् षट्सहस्राधिकम् दशसहस्रात् दशसहस्रे षट्सहस्रं युज्य अर्थात् षोडशसहस्रम् अस्य जपः भवति। अन्ते सुसमेधितकृशानौ सुसमेधितविधिपूर्वकम् अग्नेः आधानं कृत्वा तदनन्तरम् अस्मिन् तिल सर्षप तण्डुल शाली हविः आज्य इत्यादीनां होमः क्रियते और मारणार्थम् अत्र उत्तुङ्गप्रचेता अर्थात् अपि दहन समीरौ धराव्योम संगे उच्च उत्तुङ्गप्रचेता किम् अकारेण एवं ध्यायते यत् अकारः पूर्वस्यां दिशि पर्वताकारः, ककारः पश्चिमदिशायां महासलिलसमुद्राकारः, चकारः प्रलयाग्निरूपः और दक्षिण दिशायां तकारः वायुरूपं धृत्वा और तकारः महाधरारूपं धृत्वा अधस्तात् पकारः आकाशरूपं धृत्वा परितः साधकस्य शत्रूणां परितः पुरतः अस्य मंत्रस्य अक्षराणि पृथिवी तेजो वायु आकाश इति पंचभूतात्मकं रूपं धृत्वा और तदनन्तरं सम्पूर्णं किं पृथिवी रूपं धारयन् शत्रोः विनाशाय उद्यताः सन्ति। तो सशत्रुः विपक्षी शत्रुः सिंहः वा व्याघ्रः वा हस्ती वा सर्पः वा हिंसकः पशु वा चौरः वा सह विपक्षी शत्रुः सिंह व्याघ्र हस्ती सर्प पशु चौरादिभिः आवृतः तेभ्यः उत्पीड्यमानः स्थितः अतीव खेदखिन्नः इति भावयन् संकोचकमन्त्रेण मंत्रस्य जपेन शत्रूणां झटिति निग्रहः भवति। तो तदनन्तरं साधकेन एवं चिन्तनीयं य उक्त पर्वतादि प्रचेताभिः पंचमहाभूतेभ्यः परिवीतः शत्रुः श्वास प्रश्वासयोः संकोचः भवति। हम लोम इति वर्णेभ्यः ओम इति मंत्रेण आकाचाटा तप य सानुस्वारेभ्यः हृल्लेखः दुंसः इति अक्षरेभ्यः शरीरे मुखादि छिद्राणि तस्य स्तम्भितानि तत्र स्तम्भितानि सन्ति। एवं भावयन् मनसः महाप्रलयाग्निरूप हुं फट् स्वाहा इत्यक्षरेभ्यः शत्रुः भस्मसात् अभूत् एवं भावयन् मंत्रस्य जपः क्रियते। ते मनसा निष्ठचिन्तनं तर्हि एव पातकं भवति यदि विधिपूर्वकं भवति। हिंसा चैव अविधानतः, अविधानतः यदि हिंसा क्रियते तर्हि पातकाय भवति। शारीरं हिंसा भवति, शारीरं हिंसा भवति परद्रव्येषु अविज्ञानं हिंसा चैव अविधानतः और मनसा अनिष्टचिन्तनं चैव पातकं मानसं स्मृतम्। अनिष्टचिन्तनं यदि तथैव क्रियते, ये केचन जनाः उल्बणस्वभावाः रजोगुणिनः अर्थात ये अतीव रजप्रधानाः सन्ति असुरप्रकृतिकाः यद्वा मनुष्यप्रकृतिकाः तेभ्यः सहसा तेभ्यः विशुद्धसत्त्वप्रधाने वैष्णवादि उपास्तौ तेषां प्रवेशः न भवति। तो अत एव एवं यक्षानुरूपा बलि दीयते। तत्र संकोचमन्त्रं जपन् संकोचमन्त्रस्य शत्रुं यः कश्चित् अनिष्टं चिन्तयति तं भावयन् यद्वा अत्र शत्रु इति पदेन अन्येषामपि ये राग लोभ मोहादय शत्रवः तान्
एवं भावयन् मन्त्रस्य जपं कुर्यात्। तेन मनसा निष्ठचिन्तनं जन्यं प्रत्यवायः न भवति, यतो हि विधिपूर्वकम् आगमोक्त विधिपूर्वकम् एव तत्र अनिष्टचिन्तनं यद्वा अभिचारादिकं क्रियते। तो एतावता संकोचमन्त्रस्य विधानं प्राप्तम्। तदनन्तरम् अश्वारूढः मन्त्रोद्धारः। यो निर्वियत्स नेत्रं परमे वर्णास्तथास्तिगं मेदः रक्तस्थदृग्दुठान्तस्तारोद्योऽयं मनुदर्शारणयुक्तः। हयगौरी मनु अस्य पर्याय हयारूढ़ा मनुः, हयगौरी मनुः और अस्य अश्वारूढ़ा मनुः इत्यस्य बहुविधा पर्यायाः सन्ति। ललितोपाख्याने भगवत्याः दण्डनायिकायाः भगवत्याः अंकुशात् अस्य उत्पत्तिः जाता। अश्वारूढ़ा धिष्ठिता अश्वकोटिकोटिभिरावृता तत्र ललिता सहस्रनामसु वर्तते न वा? किमुं मणिजी अद्य येषां कृते न प्रेषितं किम्? ये अस्य नाम किं सती इत्यस्य कृते। किमुं मणिजी? जी स्वामी शरण। इस सती इत्यस्य कृते लिंग प्रेषितं न वा? मम ध्वनि न आयाति किम्? आया प्रणाम मैं प्रेषितम स्वामी चरण। अच्छा, प्रेषितम्। अद्यावधिकः कश्चित् कश्चिदपि नोपस्थितः। जी हयारूढ़ा मनुः अश्वारूढ़ा धिष्ठिताश्वकोटिकोटिभिरावृता। हयारूढ़ा मनु इत्यस्य व्याख्यायाम् असंख्याका चित्तवृत्तयः एव विषयेषु सृक्तञ्जनवनितादिषु शब्दस्पर्शरूपरसगन्धादिषु प्रकीर्णाः बहिरमुगतयाः बहिर्निर्गच्छन्त्यः वृत्तयः एव भवन्ति। किं तासां तत्तद्विषयेभ्यः तत् आकृष्य पुनः स्वमनसि अर्थात यत् वृत्ति निरोध शेषिणी दृष्टुः स्वरूपे अवस्थापनं भवति अश्वारूढ़ायाः व्यापारः। अश्वारूढ़ाधिष्ठिता अश्व कोटिकोटिभिरावृता। तो बहिर्मुखतया परांजिखानि व्यतिरिक्त स्वयंभू तस्मात् परां पश्यति नान्तरात्मन् कश्चिद्धीरा प्रत्यगात्मानमैक्षत आवृत्त चक्षुरमृतत्वम् इच्छन् असौ कश्चिद्धीरा कः खलु यः मातुः चरणोपासकः। यद्किमपि यत्न साध्यं महता यत्नेनापि यद्दुस्साध्यं भवति तद्देव्याः सपर्या तद्देव्याः उपासनया अंजसैव सिद्ध्यति। तो अत्र अश्वारूढ़ः इत्यस्य मंत्रस्य उद्धारः किं भवति? योनिः अश्वारूढ़ायाः प्रणवानन्तरं सर्वादो ओंकारः तदनन्तरम् ओम प्रणवानन्तरं पाशशक्त्याङ्कुशशक्तित्रयं योजम्। पाशबीजं किम्? आम्। शक्त्यक्षरः ह्रीम्। अंकुश अक्षरः क्रोम्। एतेषां एतान् विनियुज्य कति भवन्ति? त्रयोदशारणा। अत्र यद्यपि दशारणमन्त्रः वर्तते तथापि तथा च त्रयोदशारणा भवति। द्वाभ्यां हृदयम् आम् अर्थात् आम् ह्रीं हृदयाय नमः, क्रोम आम् हृदयाय नमः, ह्रीं श्री स्वाहा, क्रोम शिखाय वषट्, आम् ह्रीं क्रोम अश्वारूढ़ाय, आम् ह्रीं क्रोम एहि एहि इति कवचाय हुं परमेश्वरी नेत्रत्रयाय वषट्, आं ह्रीं क्रों एहि परमेश्वरी स्वाहा इति अस्त्राय फट्। एवं अस्य विनियोगादिकं करणीयम्। षोडशकोष्ठानि लिखित्वा मध्यचतुष्के प्रणवं ससाध्यं लिखेत। अधावशिष अत्र अश्वारूढ़ निर्माण आदौ अश्वारूढ़ मंत्रस्य उद्धारः तदनन्तरम् अश्वारूढ़ मंत्रस्य किं प्रयोगः। प्रयोगे किं भवति? षोडशकोष्ठानि लिखित्वा। षोडशकोष्ठानि कथं भविष्यन्ति? एकस्मिन् चतुष्कोणं लिखित्वा और चत्वारि कोष्ठानि रेखा तिर्यक् चत्वारि रेखाः ऋजुः एवं कृत्वा एक षोडशकोष्ठात्मकं यन्त्रं भवति।
तो तेषु षोडशकोष्ठेषु आदौ ओम, तदनन्तरम ए, तदनन्तरम इ, तदनन्तरम अ, तदनन्तरम हि, तदनन्तरम परमवर्णः षकारः, अकारः, तदनन्तरम षकारः, तदनन्तरम श्वाकारः, तदनन्तरम रीकारः, तदनन्तरम स्वाहा। तो अस्य मन्त्रम् ओम ये हि परमेश्वरी स्वाहा एनं दशाक्षरमन्त्रं षोडशकोष्ठेषु लिखित्वा पद्मपादाचार्येनुसारेण अश्वारूढः मन्त्रे प्रणवानन्तरम् आं ह्रीं क्रोम् इति अधिकं नियुज्य भवति त्रयोदशाक्षरं मन्त्रः। मूलमन्त्रं षोडशाक्षरम् एव। तो अश्वारूढः मन्त्रस्य एवं विधं यन्त्रं भवति। मध्ये प्रणवः, उपरि आं ह्रीं एहि परमेश्वरी स्वाहा। तो पद्मपादाचार्य मते पद्मपादाचार्य मते विवरणकार मते अत्र आं ह्रीं क्रोम् इति अधिकं नियुज्य भवति त्रयोदशाक्षरमन्त्रः। एवं लिखित्वा अस्य पूजनादिकं कृत्वा और अस्मिन् अयुतं जपेत् मनुमिमं सहस्रवारं मुनेत् तथा जेन ध्यातापि गिरिसुतेयं जगतीं विश्वां वशीकरोत्यनिशम्। तत्र आकर्षण इति स्थाने वशीकारः एव अस्य परमेश्वर अस्य मन्त्रस्य तत् फलं प्रोक्तम्। अयुते अयुतं 10,000 अस्य जपः भवति, सहस्रवारं होमः भवति। ध्यातापि गिरिसुतेयं जगतीम् एवं ध्यात्वा अग्रे वक्ष्यमाणध्यानश्लोके यत् देव्याः रूपं प्रोक्तं तं ध्यायमानः कराग्रे नवकनकमयीम् अश्वारूढा कराग्रे नवकनकमयीं वित्रयष्टिं दधाना दक्षिण्येनान्यन आनयन्तीं स्फुरिततनुतता पाशबद्धां सुसाध्याम्। अश्वारूढ़ा भगवती अश्वम् आरोहति, हस्तेन नवकनकमयीं नवकनक हाटक सुवर्णमयी वेत्रयष्टिं धारयति, दक्षेण आनयन्तीं स्फुरिततनुलतां पाशबद्धां स्वाध्यां स्फुरिततनुलताम् आनयन्ति। देवीं नित्यप्रसन्नां नवशशधरबिम्बां शशधरः चन्द्रमा तस्य बिम्बसदृशी नित्यप्रसन्ना हयारूढ़ां भगवतीं ध्यायमानः त्रिनेत्रां और सर्वाभरणयुक्ता तत्र स्वसमानवेषाभिर इत्यादि अन्य वेश आभरण इत्यादीनि मुख्य भगवती पराम्बा सदृशम् एव भवति। देवी नित्यं प्रसन्नां ध्यायन् तद्यात् आद्यानवत्याम्। आद्या अत्र भगवत्या हयाम्बाया हय गौरी हय गौर्याः एव आद्या इति पर्यायः। दद्याद् आद्यानवद्यां प्रवरफलसुखप्राप्तिहृद्यां श्रियं वः। अनवद्या आद्या हयारूढाम्बा प्रवरफलसुखा प्राप्तिहृद्यां हृद्यां प्रवलफलसुखप्राप्तिं दद्यात् श्रियं वः परार्थे वः और स्वार्धे नः। एवं ध्यायमानः यदि 10,000 मनुं जपेत् सहस्रवारं होमं कुर्यात् तेन विश्वां वशीकरोत्यनिशम्। जगतीं तस्य जगती एव तस्य वशे तिष्ठति। विद्ययानुदिन हृदयानया होमकर्म वरहेमदायि तत् कामितां सपदि वामलोचनां मानयेदपि च मारपीडिताम्। तो योषिदादि आगणित तत्र मुख्यं फलं विश्ववश्यम्। त्रिलोकीमप्याशु भ्रमयति रवीन्दुस्तनयुगाम्। अवरफलं ये ऐहिकं सृक्चन्दनवनितादि फलेषु एव परिमिताः तेषां कृते योषिताकर्षणम् अपि अनेन सिद्ध्यति। सपदि वामलोचनां मारपीडिताम् आनयेत। हवनक्रिया सपदि वश्यकरी मधुरा सेवकपटुना पटुना पठ्यताम्। पटुना हवन क्रिया तपदी वामलोचनामानयेदपि च मारपीडितां मक्रिया तपदी वश्यकरी मधुरा वसेक पटुना पटुना सदृशो न कश्चन जगत्यपरो मनुना अमुना नयन कर्म विदौ वारे चाप्ता रूपा शिरसि गिरिसुता शक्तिरूपा ललाटे रव्य रल्य क्षुणस्ततो विधिरभि नम हवन सामग्री किं स्यात्?
होमः केन द्रव्येण क्रियते? पटुना, मधुरासेवकपटना। त्रिमधुरेण, त्रिमधुरं किं? त्रिमधुरं किं भवति? गुडम मधु, विदि और द और एकं भवति नारिकेलं। नारिकेलं त्रिमधुना लवणेन सह, यद्वा चन्दनेन सह, त्रिमधुरयुक्तलवणेन त्रिमधुरयुक्तचन्दनेन वा। अत्र पटुः पाटीरः इति चन्दनपर्यायः। तत्र पाटीर एव पटुः इति केषाञ्चित् मतं वर्तते। तो पटु इति युक्ते सति चन्दनेन लेपनं कुर्यात्, यद्वा पाटीरेण अथवा लवणेनैव, लवणं वा। क्वचित् लवणस्य निषेधः किं वर्तते, निषिद्धं वर्तते। होमः यः वह्नौ लवणं हुने चेत् स कुष्ठी भवति। चण्ड्यामपि एक एव मन्त्रः वर्तते यत् यत्र लवणेन आहुतिः दीयते। अत्र त्रिमधुरयुक्तेन लवणेन आहुतिः दीयते, तेन वशीकरणं भवति, साध्याकर्षणं भवति। तत्र साधकस्य आकर्षणाय अश्वारूढासदृशम् अन्यत् कश्चिदपि मनुः नास्ति। इदानीम् अमठन्यासः, अकारः मकारः ठकारः, अमठ इति नाम कश्चित् देवः भवति। तो अस्मिन् अमठ इति कश्चित् न्यासविशेषः भवति। तत्र अकार मकार ठकार इत्यनयोः यतोहि येषां विनियोगः भवति, अत एव अस्य नाम अमठः। वाणी स्यात्ताररूपा शिरसिगिरिसुता शक्तिरूपा ललाटे, रव्यग्न्यक्षणोः तथा मसौ विधुरपि वदना वेष्टिनिट्टान्तरूपा। श्रीजिह्वायां स्वरूपा अपि अभिमतगर्हितौ स्वहौ दीर्घयुक्तौ, एवं व्यासो मुखे श्रीविभवसुखयशः कान्तिमेधाकरः स्यात्। कान्तिवर्धकः मेधावर्धकः भवति अमठन्यासः। अमठः किम्? अत्र अकार मकार ठकार इति वर्णत्रयाणां न्यासः क्रियते स्वशरीरे। स्वशरीरे शिरसि ओंकारः और शक्तिरूपा ललाटे गिरिसुता, अव्यग्निरूपा रवि, अग्निरूपा अक्षणौ ललाटे अमौ, और आपीटान्तरूपा टकारस्य अन्तः ठ, ततो ठकारस्य विधुः वदनवेष्टे मुखे। तत्र अ म ठ इति वर्णत्रयाणां त्रैवर्णिकस्य यत् न्यासः क्रियते, अतएव अस्य नाम अमठन्यास इति कृतम्। एवं न्यासः श्रीविभवसुखयशः कान्तिमेधाकरः स्यात्। लक्ष्मीनारायणबृहति श्रियहर्ष्यादयः अस्य अमठन्यासस्य ऋषयः लक्ष्मीनारायणौ ऋषयः, और बृहति श्रियः, बृहति छंदः, श्री देवता, श्रीं बीजम, क्लीं शक्ति, और सर मेधा, मेधा लक्ष्मी इत्यादि प्राप्त्यर्थं न्यासे विनियोगाय नमः सर्वांगे। तो एवं अमठन्यासस्य अपि बहुमाहात्म्यं वर्तते। अत्र यद्यपि राघवभट्टेन यत् तत्र किं नाम राघवभट्ट शारदातिलकस्य टीकायां यत् लिखितं, तत्र ओम ओम श्रीं श्रीकरी स्वाहा धनकरी शिखा धान्यकरी वरम कवच रिद्धिकरी नेत्रं पुष्टिकरी अस्त्रम् इति लिखितं। तत्र शारदातिलके पदार्थादर्श टीका शारदातिलकस्य राघवभट्टीया वर्तते। तस्मिन् अस्य न्यासविधानम् अमठन्यासविधानं भिन्नतया वर्तते। तो तत्र अमठ इति केवलं नामतः एव, वस्तुतस्तु शब्दगत्या अकार मकार ठकार इति त्रिस्त्रीणां त्रयाणाम् एव यत्र न्यासः भवति तस्यैव नाम अमठन्यासः। तो एवं 34 पटलः अस्माभिः सम्यगधीतं। तदनन्तरं प्राणप्रतिष्ठा मनोः श्वः किञ्चित् विचारः भविष्यति। किञ्चित् तस्य दिङ्मात्रं माधव दीयते। प्राणप्रतिष्ठानमनोर्विधानं प्रवक्ष्यते सम्प्रति सर्वसिद्ध्यै, यस्मादृदेशौ कथितप्रयोगा व्यर्था भवेयुर्गतजीवकल्पाः। तो
सर्वेषु अपि प्रयोगेषु तत्र प्रयोग इति नाम मारणमोहनवश्यं स्तम्भनोच्चाटनविद्वेषणादौ अन्यत्रपि पूजनादौ यत्र होमादिकं क्रियते वह्नि इत्यादि आधानं क्रियते यन्त्रविग्रहादौ पूजनं क्रियते तत्र सर्वादौ प्राणप्रतिष्ठा अवश्यमेव विधेया आत्मप्रतिष्ठा विद्युतः भवति एकस्तु यन्त्रविग्रहादौ भगवत्याः प्रतिष्ठा भवति भगवतः वा प्रतिष्ठा भवति द्वितीयं शरीरे दिव्यत्वाधानाय अर्थात नादेवो देवमर्चेत् इति रीत्या स्वशरीरे दिव्यत्वं जनयितुम् अपि स्वशरीरे प्राणप्रतिष्ठा क्रियते प्रोक्ता पूर्वं ममुष्य शब्दमथ च प्राणा इह प्राणकाः तद्वद् जीव इह स्थिते च तथा सर्वेन्द्रियाणि इति च तद्वद् वाङ्मनसि दृशं श्रुतमथो गानं च स प्राणकं सैवैहागमथो त्ययुक् सुगचिरे तिष्ठन्तु तद्वन्द्वयुक् ఈ మంత్రస్య అస్య ఉద్ధార ఏవం భవిష్యతి ఈ अमुष्य शब्दस्य अमुष्य प्राणाः तत्र मम प्राणाः अमुष्य देवताः यथवा गणपतेः प्राणा इह प्राणाः गणपतेः जीवः इह स्थिताः महागणपतेः सर्वेन्द्रियाणि वाङ्मनसि चक्षुः श्रोत्रं घ्राणं घ्राणप्राणादीनि यहिवागत्य अस्मिन् यन्त्रे विग्रहे यद्वा अस्मिन् स्थाने सुखं चिरं सुखं सुखचिरे तिष्ठन्तु इत्ययुक्त इहागत्य सैव इह आगमथो सैव इह आगत्य त्ययुक् आगमथो आगत्य एवं अस्य उद्धारः भविष्यति उद्धारः आगत्य सुखचिरे तिष्ठन्तु सुखं चिरं तिष्ठन्तु ठद्वयं स्वाहा अस्य प्राणप्रतिष्ठा मंत्रस्य ऋषि ब्रह्मा हरिहरः अर्थात् त्रिदेवता ऋषयः सन्ति ऋग्यजुः छन्दः ऋग्यजुषाः सामकं ऋग्यजुस्साम इति देवता अतिच्छन्दः अस्य भवति छन्दः ऋषयः और ऋग्यजुस्साम देवता अतिच्छन्दः भवति यद्वात्र एवं विधि हरिहरः देवता और मुनित्वे स्थिता एवं अन्वयः भविष्यति मुनित्व इत्यस्य छन्दश्चर्यविषुम् इत्यनेन अन्वयः कृते सति ऋग्यजुस्साम इति ऋषयः विधिहरिहरः देवता और छन्दसः अतिच्छन्दः अतिच्छन्दः अपि कश्चित् भवति किम् अतिच्छन्दः अतिजगति तो वर्तते अतिजगति अति इत्युक्ते अतिजगति छन्दः सृष्टि या जगताम् अनादिनिधना सर्वस्य चेष्टा करो प्राणशक्तिः किं भवति सृष्टि या जगताम् अनादिनिधना प्राणशक्तिः सृष्टेः पूर्वमपि वर्तमाना इदानीं सर्वां सृष्टिं सम्पूर्णां सृष्टिम् आब्रह्मस्तम्भपर्यन्तं सूक्ष्म शरीराभिमानी लिंग शरीर इति रूपेण व्यष्टि शरीरं व्याप्नोति और समष्टि शरीराभिमानिनं ब्रह्मांडं व्याप्नोति सूत्रात्मा इति नामधेय सूत्रात्मना सूत्रात्मा रूपेण ब्रह्मांडं व्याप्नोति लिंग शरीर रूपेण व्यष्टि शरीरं व्याप्नोति का प्राणशक्तिः प्राणाख्या प्रकृतिः सृष्टि या जगताम् अनादिनिधना सर्वं जनयतिश्चेतो चेतोंशून् प्राणः जनयति सर्वं चेतोंशून् पुरुषं पृथक् इति गौडपादाचार्या वर्याः सर्वं जनयति प्राणः चेतोंशून् पुरुषं पृथक् प्राणस्य प्राणात् एव सर्वं निर्गच्छति प्राणाख्या सृष्टि या जगताम् अनादिनिधना अनादिनिधना यः सृष्टेः पूर्वम् आसीत् तस्य उत्पत्ति स्थितिलय इत्यादीनि न भवन्ति सर्वस्य चेष्टा करी यया अधिष्ठिता प्राणेन अधिष्ठिता जगति चेष्टति नो चेत् निष्प्राणः निर्जीवः सर्वो जनः निपतेत् कथं बहुवी यदि निष्प्राणः भवति निष्प्राणः तु मृततः तस्य स चेष्टां विधातुं न शक्ष्यति कश्चित्
प्राणाख्या प्रकृति ही सर्वस्य चेष्टा करी, प्राणाख्या प्रकृति ही क्रियामय वपु क्रियाशक्तिमयी प्राणरूपिणी या प्रकृति मूल प्रकृति ही सा परा देवता अस्मान् किं करोतु, सा परा देवता इति दिव्याः अत्र निरूपणं प्रोक्तं। प्रत्येकं कार्यवरणे प्रतिगतलिपिभिर्बिन्दुयुक्तैर्धराद्ये शब्दाद्ये श्रोत्रमुख्यैर्वदनकरमुखैः तत्क्रियाभिक्रमेण बुद्धेशात्मनेन्द्रैः रूपरि च विलसज्जातिभिः षड्भिरेवं कुर्यादङ्गानि सम्यग् विशदमतिरयो विश्वरूपत्वसिद्ध्यै। यथा प्राणशक्तिः विश्वं व्याप्नोति विश्वरूपाकार, एवमेव साधकाः प्राणशक्तिं तत्र प्राणशक्तिः मंत्राक्षरान् अपि व्याप्नोति। प्राणशक्त्या वर्णाक्षराणि व्याप्तानि भवन्ति। प्राणशक्तिः वर्णाक्षराणि चिदग्निना संयुक्ताः सन् उपरि गच्छति, तत्र मध्यमा पश्यन्ति और वैखरी इति रूपम् आसाद्य वैखरी विश्वविग्रह, वैखरी आगम सिद्धांते वैखरी विश्वविग्रह इति भवति। वैखरी विश्वविग्रह मध्यमा हिरण्यगर्भस्थानीय व्यष्टि बुद्धिस्थानीय महत्तत्वस्थानीय भवति, मध्यमा पश्यन्ति भवति, ईश्वरस्थानीय पश्यन्ति, और परा भवति शिवयोः ऐक्यस्थानीय परम सामरस्य शिवयोः सामरस्य रूपिणी परा भवति। तो विश्वरूपत्व सिद्धये विश्वं वैखरी विश्वविग्रह विश्वात्मैक्य सिद्ध्यर्थं भगवत्याः अकचटादि ककारादि वर्णेभ्यः प्रतिगत लिपिभिः कं खं गं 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 हृदयाय नमः चं चं जं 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 हृदय स्वाहा टंग ठंग नग ठंग शिखायै षट तंग धग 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 कवचाय ओम बम भम बम भम भम नेत्रत्रियाय वोषज्ञानलमर्षाय फट् इत्यादिक्रमेण न्यासजालं विधाय किं भवति विश्वविग्रहः भवति। यथा वायुः सर्वत्र गोमहां, वायु सर्वव्यापी भवति न वा? क्यों जी बॉबी जी? सर्वव्यापी वायोः प्राणात्मकत्वात् सर्वव्यापकत्वं भवति। पृथिवीं व्याप्नोति, जलं व्याप्नोति, अग्निं व्याप्नोति। सदश्च वायुः अग्निं व्याप्नोति और वायोः स्पर्शात्मकत्वं आकाशः वायुं व्याप्नोति। तस्मिन्नपो मातरिश्वा दधात्। तो एवं प्राणस्य चैतन्यात्मकत्वात् सर्वव्यापकत्वात् सूत्रात्मनः प्राणस्य भवति विश्वात्मकत्वं विश्वरूपत्वसिद्ध्यर्थं कुर्यादङ्गानि सम्यग् विशदमतिरथो। विशदमति यततीव बुद्धिविद्वद्भिः एव एवं करणीयं भवति। नाभिर्देशादापदं पाशबीजम् अत्र आं ह्रीं क्रोम् इति नाभिदेशात् चरणपर्यन्तं पाशबीजं, नाभिदेशात् हृदयात् नाभिपर्यन्तं शक्तिबीजं, हृदयात् ललाटपर्यन्तम् अंकुशबीजम्, एवं पाश अंकुश इत्यादीनां प्राणशक्ति प्राणमन्त्रस्य प्राणप्रतिष्ठापनमन्त्रस्य स्वशरीरेऽपि न्यासं कृत्वा तर्ह्येव तु मन्त्रविग्रहादौ न्यासः साफल्यमेष्यति। यदि स्वशरीरे न्यस्तगात्रः नास्ति तर्हि प्राणादौ तस्य प्राणप्रतिष्ठायां कथं करिष्यति? यः न्यस्तगात्रः तत्र न्यस्तगात्रः अपि सकृदेव कदाचित् प्राणप्रतिष्ठायां दक्षिणादिलोभेन स्वशरीरे इति प्राणप्रतिष्ठां विधाय तत्र देवालयादौ अधिकारः न भवति। ये प्राणोपासकाः, ये कुलीना ब्राह्मणा प्राणोपासका, प्राणस्य वायोः गुणं किं भवति? क्यों बाबू जी? स्पर्शः। वायुः स्पर्शः। वायोः गुणं किं? गुणः स्पर्शः। वायुः स्पर्शात्मको महान्। ये स्पृश्य विवेकवन्तः सन्ति, ये स्पृश्य विवेकवन्तः प्राणायामादौ निरताः अनुरूपेषु ब्राह्मणेषु स्थिताः तेषां केषाञ्चित् एव कुलीनानां भवति प्राणप्रतिष्ठायाम् अधिकारः। तो तेभ्यः ये प्राणप्रतिष्ठा मंत्रस्य स्वशरीरे सदैव न्यासादिकं क्रियते।
भवतु सुखकरी प्राणशक्तिः परानः रक्ताम्बोधिस्तपोतो लसतरुणसरो जातिरूढः कराब्जै। ये अग्रे किं वर्तते राम द्विवेदी महाभाग। द्विवेदी जी सन्ति क्वचित् प्रस्थिता वा। पाशं कोदण्ड मिक्षु बहुधा स्मर्यते भरद्वाज प्राण प्रतिष्ठा मंत्रः। जी गुरुदेव। जी स्वामी जी। रक्ताम्बोधिस्तपोतो लसतरुणसजो जातिरूढः कराब्जै। पाशं न स्मर्यते। न स्मर्यते। पाशं पाशं कोदण्डमीक्षु भवगुणमप्यङ्कुशं पञ्चबाणान् बिभ्राणासृक्कपालं तृणेन लसितां पीनवक्तोरुहाढ्यां देवी बालार्कवर्णा भवत सुखकरी प्राणशक्तिः परानः। तो एवं विधिपूर्वक उपासिता आराधिता प्राणशक्तिः अन्येषाम् उपकाराय भवति। ते ईदृशेभ्यः प्रतिष्ठितं यन्त्रविग्रहादिकं विग्रहेषु एतेषामेव प्राणशक्ति उपासकापि उपासकेभ्यः यत् क्रियते प्राणशक्ति उपासकेभ्यः एव प्राणप्रतिष्ठा क्रियते सर्व येन केनापि नहि। यः अस्माभिः कस्य कामकला कामबीजस्य प्रयोगविधानम् अधिगतम् अद्य शक्तिबीजः सृष्टिसंहारपर्यन्तं शरीरे परिचिन्तयेत्। शक्तिबीजस्वरूपात् सृष्ट्वा संहरते यदा सृष्टिसंहारपर्यन्तं शरीरे परिचिन्तयेत्। इदानीं तार्तीयबीजसाधनं मा। अस्यैव तार्तीयबीजं शूलबीजं त्रिशूलबीजं शक्तिबीजम् इत्यादि अनेकाः पर्यायाः सन्ति। शक्तिबीज स्वरूपा तो तृतीया बीजावलंबिनी अमृताख्या पराशक्ति इत्यर्थः। अस्य तृतीय बीजस्य अमृताशक्ति तर्हि संध्यादि प्रसंगे किमुच्यते तन्नः अमृता प्रचोदयात्। त्रिपुरेश्वरी विद्महि शक्तिकूटेश्वरी धीमहि तन्नो अमृता प्रचोदयात्। ये संहारान्ते मूलाद् ब्रह्मरन्ध्रावधि आरोहति संहरते मूलम् आरभ्य अत्रापि एकैकस्य बीजस्य कुण्डलिनी बुद्ध्या मूलाधारम् आरभ्य ब्रह्मरन्ध्रपर्यन्तं कुण्डलिनी रूपेण उद्गच्छति इति ध्यानं कुर्यात्। सृष्टिसंहारपर्यन्तम् अकुल सृष्टिर्भवति अकुलसहस्रारं भवति मूलाधारात् अपि अधस्तात् यत्र श्रीचक्रस्य भूपुरादीनां अर्चना क्रियते तद्भवति अकुलसहस्रारं। कुलस्थानं भवति उपरि। यद्वा अकुलसहस्रारं कुलसहस्रारं कुण्डलिनी अकुलं कुलं शक्तिरित्याहु अकुलं शिव उच्यते इति रीत्या कुलकुण्डलिन्याः अभ्यन्तरे अकुलं कुण्डलिन्याः अतीतं। यदा शिवः कुण्डलिनी रूपिणी कुलकुण्डलिनी यत्र अकुले परमशिवे ऐक्यं भजति अर्थात् सहस्रारे द्वादशान्ते कुलस्थानाद अकुलस्थान पर्यंत सहस्रारात् मूल पर्यंतम मूलाधारात् सहस्रार पर्यंतम परिचिन्तयेत योगी एवं परिचिन्तयेत। तो अस्य शक्तिबीजस्य ध्यानं किं ततो भवति देवेशी वैनतेय इवापर नागानां दर्शनादेव जडीकरणकारकः। अत्र नागस्थानीयानां रोगाणां नागस्थानीयानां रोगाणां कृते अपरः वैनतेयः भवति। अर्थात् दृष्टस्य दर्शनेनैव तस्य दृष्ट्या एव रोगाणां प्रशमः जायते। किरन्ती मङ्गेभ्यः किरणनिकुरन्तामृतमयं मदरसं। किमपि किरन्ती मङ्गेभ्यः अमृतरसं हिमकरशिलाभङ्गिभिः रुचिभिः ससर्पाणां दर्पं शमयति शकुन्ताधिपैव ज्वरपृष्ठान् दृष्ट्या सुखयति सुधाधारसिरे। ज्वर इति नामैकदेशे नामग्रहण ज्वर इति उक्ते सति सर्वेषामेव रोगाणां दृष्टिपातेनैव तस्य प्रशमनकरत्वं भवति।
ततो भवति देवेशी वैयते इवापरः नागानां दर्शनादेव जडीकरणकारकं यथा वैनतेय दर्शनेनैव सर्वे नागा जडीभूता स्तम्भिताः भवन्ति तेनैव तस्य अस्य शक्तिबीजतार्कीय बीजस्य उपासकस्य दर्शनेनैव सर्वेपि रोगादयः अग्रे वक्ष्यति ते केते ये नागस्थानीयाः के सन्ति ते सर्वे नश्यन्ति यद्वा ते सर्वे पलायन्ते देहिनाम् अमृतासार धीरधाराधरोपमः स्थिरकृत्यमसङ्ख्याख्य शङ्काख्य विशोपविशनाशकः देहिनाम् अमृतासार अमृतस्य आसार धीर धाराधरोपमः अधीरधारायाः धरः मेघः तदुपमः अमृतस्य धारामृतस्य आसारं वर्षन्तं मेघसदृशं स तु जायते तार्तीयबीजस्य उपासकः त्रिविधः विषं स्थावरं कृत्रिमं चैव जङ्गमं चापि यद्विषं स्थिरं विषं कृत्रिमं विषं जङ्गमं विषं शङ्काख्य इत्यस्य पंचमे संख्याख्य अत्र पाठभेदः वर्तते संख्याख्य अत्र संख्या इति भवति संख्या तत् विषम भवति संख्या इति देशभाषायां स्थावर कृत्रिम जंगम इत्यादि विषाणाम् उपविषाणां स नाशकः भवति तस्य दर्शनेनैव एतेषां प्रभावः निष्प्रभावाः भवन्ति विषादयः उपविषादयः दुष्टव्याधिग्रहाः अनेक डाकिनी रूपिका गणाः दुष्टव्याधयः अनेकविधा ग्रहाः भूतप्रेतपिशाच येषां समूहः त्रिनेत्र इव दृश्यते त्रिनेत्रः शिवः भैरवः यथा भैरवं दृष्ट्वा दुष्टव्याधिग्रह डाकिनी शाकिनी ते द्रष्टुं च शक्ता न ते येषां दर्शनेनैव इमे भीतात्रस्ता पलायन्ते तादृशं महत्फलं भवति अस्य तृतीयबीजस्य अर्थात् शक्तिबीजस्य साधकस्य दर्शनेनैव अथवा येन विद्येयं परिपूर्णा विचिन्त्यते अथवा येन विद्येयं खण्डशः कृत्वा एकैकं बीजशः कृत्वा अर्थात् व्यस्तोपासनम् उक्तं तृतीयबीजस्य द्वितीयबीजस्य कामपुरुषार्थपरत्वात् योषिताकर्षणवशीकरणादिप्रयोगः वाग्भवबीजस्य सारस्वत अद्भुतसारस्वतादिप्राप्तिः और अस्य सर्वव्याधीनां प्रशामकत्व सिद्धिः एवं यदि त्रयाणामेव बीजानां त्रयाणां व्यस्तोपासनम् उक्त्वा इदानीं समस्तोपासनम् उक्त्वा समस्तोपासनया किं भविष्यति अथवा येन विद्येयं परिपूर्णा विचिन्त्यते जन्ममण्डल हृदपद्म मुखमण्डलमध्यगा केवलैव महेशानी पद्मरागसमप्रभा तस्याष्टगुणमैश्वर्यम् अचिरात् सम्प्रवर्तते एकैकस्य बीजस्य एवं विधा फलम् उक्त्वा त्रयाणां फलं किं भवति जन्ममण्डलहृदपद्म अर्थात् जन्ममण्डलं भवति स्वाधिष्ठानचक्रे हृदयचक्रे हृदये मुखे एषु स्थितानां त्रयाणां बीजानां एष स्थानानि तत्तत्क्रमानुरोधेन भिन्नं भिन्नं भवति क्वचित् वाग्भवस्य मूलाधारे और हृदये भवति कामबीजस्य और आज्ञाचक्रम् आरभ्य सहस्रारपर्यन्तं भवति शक्तिबीजस्य स्थानं तत्तद्स्थानेषु अन्यत्र तु ऐन्द्रस्यैव शलासनस्य ददति मध्ये ललाटप्रभां तो ऐं बीजस्य भवति ललाटे चिन्तनं लघुआचार्यमते ऐन्द्रस्यैव शरासनस्य ददति मध्ये ललाटप्रभम् ऐं बीजस्य इंद्रधनुष सदृशी प्रभा ललाटमध्ये चिन्त्यते शौक्लीं कान्तिमनुष्णगौरिव शिरो ध्यायन्ति शौक्लीं कान्तिमनुष्णगौरिव शिरो ध्यायन्ति मूर्धनि स्थितम् मूर्धनि सहस्रारे पदमे सकार तत्र शौक्लीं शुक्लस्य श्वेतवर्णकान्ति अतीव शीतलं सहस्रारे ध्यायते शौक्लीं कान्तिमनुष्णगौरिव शिरो ध्यायन्ति मूर्धनि स्थितं किं भवति ऐन्द्रस्यैव शरासनदति मध्ये ललाटप्रभां
ह्रौं क्लीं कान्तिमनुष्णगौरिव शिरो ध्यायन्ति मूलेशताम् हृदये भवति तृतीयबीजस्य ध्यानं सौबीजस्य ध्यानं ह्रौं क्लीं कान्तिमनुष्णगौरिव शिरो ध्यायन्ति मूर्ध्नि क्लींकारः ऐन्द्रस्यैव कला एषा विद्युतिरेव स्नानसुः स्थिता छिन्द्यान सहसा पदे स्त्रिबिर्गम ज्योतिर्मयि वाङ्मयम् वाङ्मयी एषा सौ हृदय स्थिता ये तृतीय बीजम हृदय स्थिता क्लीं बीजम मूर्धनि ऐं बीजम ललाटे क्लीं बीजम सहस्रारे और हृदये सौः बीजम एवं अस्य लघुवाचार्य मते एतानि स्थानानि भवन्ति अत्र भवति मूले ऐं बीजम और हृदय कमले क्लीं बीजम और सहस्रारे यदवा आज्ञाचक्रे सौः बीजम बीजानां त्रयाणां व्यस्तोपासनम् उक्त्वा पदमराग प्रभा समूल मूल हृदय भ्रूविलेषु मूलाधारे हृदये भ्रूरन्ध्रे वर्णत्रय भावनायाम् अपि सर्वतः पदमराग समप्रभावीत्या तस्य चिन्तकस्य अष्टगुणमैश्वर्यम् अणिमादिगुणाष्टकोपेता विभूतिः अणिमा लघिमा महिमा ईशित्वशित्व प्राकाम भुक्ति इच्छा प्राप्ति सर्वकाम सिद्धयः एवं तत्तत् स्थानेषु मूल हृद और भ्रूविल इति स्थानेषु एतेषां त्रयाणां बीजानां चिन्तनेन एतेषां सिद्धीनाम् अंजसैव प्राप्तिर्भवति यद् योगिभिः हठयोगिभिः महता परिश्रमपूर्वकं यत् सम्पाद्यते सिद्ध्यादीनि तत्र कौलिकेन विद्योपासकेन केवलं भगवत्याः भक्तिभावपूर्वकम् अंजसैव विनैव योगं विना सिद्धितः योगं विना एव ते तस्य सर्वापि सिद्धयः सुलभा भवन्ति। अच्छा अस्य अग्रे श्वः ध्येष्यामः। ओम नमो हम पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने ओम नमः शिवाय सततं पंचकृत्य विधायिने चिदानंद घनस्वात्मा परमार्थावभासिने ओम नमः शिवाय सततं पंचकृत्य विधायिने चिदानंद घनस्वात्मा परमार्थावभास। आचार्य